भगवद गीता चैप्टर 15 द योग ऑफ द सुप्रीम पर्सन। भगवद गीता के अधिक मास में बोले जाने वाले श्लोकास ऊर्ध्वमूलं मदशाखं अश्वत्थं प्रावव्ययं षण्णांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोद्वं प्रसृता तस्य शाखा गुणा प्रवृद्धा विषय प्रबालः अधश्च मूलानि अनुसंततानि कर्मानुबन्धीनि मनुष्य लोके न रूपमस्येह तथोपलभ्यते नन्तो न च आदर न च संप्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असंगशस्त्रेण दृढेण चित्वा ततः पदं तत्पन्मार्गितं ततः पदं तत्परिमार्गितव्यं यस्मिन् गतानि निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः पृथ्वी अध्यात्म नित्यात्म विवृत्त कामः द्वन्द्व विमुख सुख दुख संज्ञ गच्छन्ति मूला पदमं व्ययं तत् न न तत् भासते सूर्यो न शशांको न पावकः यद्गत भासत निवर्तन्ते यद्गत्वा न निवर्तन्ते तद्धाम परमं मम मम एवांशो जीवलोके जीवभूत सनातनः मनश्चष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। श्लोक नंबर 8 हरे कृष्णा यद वाप्नोति डन।